मो श्रीमहागणाधिपतै नमः हरिः ओ सरसवचसाम्बीची भवन्मुदु माधुरी भरितभुवनाकीर्तिमूर्तिर्मनोभवजिन्दरी जननिमनसो योग्यं भोग्यं नृणं तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितम् भ्रमरितसरित्कूले नीलोत्पलप्रभयाभया नतजनतमःखण्डितुण्डीरसीं विजृम्बुते अजलता पसामी कप्पा क प्रसून सेरासना प्रतिभट मनोहरी नारी कुलईक सिकामनी ही मधुर वचे सोमन्धात स्मीरा मातंगा जगामीना स्तरुनी मजुशस्तापिंचा भास्तमक परिपन्दिनः कुचभरनताः कुर्यर्भद्रं कुरङ्गविलोचना कलितकरुणाः काञ्चीबाज कपालीमहोत्सवाः कमलनुशमाकक्षारोगे विचक्षणवीक्षणा कुमुद सुकृतक्रीडाचूडालकुस्तलभन्धुरा रुचिररुचिविस्थापि च स्त्री प्रपञ्च न चुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथा विधौ कविमण्डली वचनलहरीवासन्तीना वसन्तविभूतयः कुशलविधये भूयासुर्मे कुरङ्गविलोचना कुसुमविशिखारातेरक्ष्ण कुतूहलविभ्रम कबलिततमस्काण्डास्तुण्डिरमण्डलमण्डना सरसिजवनीसन्तानानमरुस्तु सरसिजवनी नयनसरुनिर्नेदीयांस कथानुभवन्ति मे तरुणजलदस्यामा फलविभ्रमा अचरममिषं दीनं दीनध्वजस्य मुखश्रिया सरसिजभुवो या गते च मञ्जुना सरसिजभुवो यानंलानं गतेन च मञ्जुना त्रिदशसदसामन्नं भिन्नं गिरा च वितन्मती തിലകയതിരം ത്രിലോചനസുന്ദരീ കമലുഷമാകക്ഷോഹി വിചക്ഷണവീക്ഷണ കുദ സുഹൃതീടൂാലുരാ रुचिररुचिभिस्तापिञ्चश्री प्रपञ्च न चुञ्चवः पुरविजयनः कम्पातीरे स्फुरन्ति मनोरथा कलितरतयः काञ्चीलीलाविदो कविमण्डलीः वचनलहरी वासन्तीनां वसन्तविभूतया कुशलविधये भूयासुर्मे कुरङ्गविलोचना कुसुमविसखारातेरक्ष्णं कुतूहलविभ्रमा कवलिततमस्काण्डस्तुण्डिरमण्डलमण्डना सरसिजवनी सन्तानान् मरन्तु दशेकरा നയനേന്ദീയാം സ കഥാഭവ തരുണജലദ്യമാശംബു സ്തപ്പലവിഭ്രമാചരമീഷം ദീനം മീനധ്യ മുഖശ്രി സരസിജഭുയാം ഗന ച മഞ്ജുന त्रिदशसदसामन्नं भिन्नं गिराच वितन्वती तिलकयति साकम्पातीरं त्रिलोचनसुन्दरी जननि भवने चक्रम्यहं कियं दमनेहसं कुपुरुषकरभ्रष्टैर्दुष्टैर्धनैरुदुर तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमतिमयिते किञ्चित् काञ्चीपुरि मणिदीपिके मुनिजनमनःपेटीरत्नं स्फुरत्करुणानटी विहरणकलागेहं काञ्चीपुरिमणिभूषणम् जगति महतो मोहव्यादे नृणां परमौषधम् पुरहद्रुसां साफल्यं पुरः परिजृम्भृताम् मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषा अमृतलहरीपूरं पारं भवाक्यपयोनिधे सुचरितफलं काञ्चीभाजो जनस्य पचेलिमम् हिमशिखरिणो वंश्यस्त्यैकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानति सकितावके। सरसकवितोन्मेष पूष सतां समुदञ्चितः प्रतिपटमहाप्रौढप्रोद्यत्कवित्वकुं त्वती नयति तरसा निद्रामुद्रं नगेश्वरकन्यके सनितजडिमारम्बा कम्पातटीनिकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलकसुमनोवाञ्च पाञ्चायुधि परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु दिषणापीर्जार्जातिरेक कथं त्वया कुमुदसुषमा मैत्री सम्यग्वतं सितकुन्तला जगति समितस्तम्भां कम्पानदी निलयामसौ श्रयतिः गलत्त चन्द्रावतं स सधर्मणि परिमलपरिपाकोद्रिकं पयोमुचिकाञ्चने सिकरिणमुनर्द्वैधीभावं सिन्यरुणा तपम् अपि च जनयन् कम्बोर्लक्ष्मि मनं मुनिकोश्यसो कुसुमधनुषक् काञ्चीदेशे च कास्ति पराक्रमः पुरुदमयितुर्वामोत्सङ्गस्थलेन सररसञ्जया सरसवित्ता भाजा सरसकविताभाजं काञ्चीपुरोदरसी मया तटपरिसरे निहार द्वेर्वचो भरिकृति कि मयि किमपि न तुलामस्मच्चेतो महेश्वरी गाहते कदानु कदानुफले ग्रही विदधति गतो व्याकुर्वान् गजेन्द्रचमत्क्रिया मरकतरुचो माहेशान मित्रहा। सुकृतविभवाः प्राञ्च काञ्चीवतं सधुरन्धरा मनसि जयसत् पारम्पर्यं मरन्दुरिस्रुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं मधुरललितं मद्गं चक्षुर्मनीषिमनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलतमोलीलं नीलारविन्दविलोचना दहनविलसत्पाला श्रीकामकोटिमुपा स्महे करतृतलसच्चूला कामारिचित्तमनोहरा मनसि चि कृपालीलां लोलालकामलिके क्षणां कला लीलाशालकविकुलवचकैरवनी सरज्जुस्नाधरा शशिधर मुकुटी पुनीतेन कम्पापुलिनतटसौहार्दतरला कथा चक्षुर्मार्गं नमस्तान्नम्रेभ्य नमस्तान्नम्रेभ्यः स्तनघरिमगर्वेण गुरुणा धानेभ्यश्चूडाभरण अमृतस्य दिशिशिरम् सदा वास्तव्येभ्यः सविधभुवि कम्पाक्यः सरितो यशो व्यापारेभ्यः सुकृत पशुपते असूयान्ते असूयन्ते काचिन्मरकतरुचो नाकिमुकुटी कदम्बं चम्भन्ति चरणनकचन्द्रांशुपटलैः तमोमुद्रां निद्रावयतु मम काञ्चीनिलनयना हरोत्सङ्गश्रीमन्मिणि गृहमहादीपकलिका अनाद्यन्ता अनाद्यन्ता काचित् सुज्जननय आनन्दजननी निरुन्धाना कान्तिं निजरुचिविलासै स्मरारे स्थारल्यं मनसि जनयन्ति स्वयमहो गलत्कम्पाशम्पा परिलसति कम्पा परिसरे सुदाडिण्डीरस्वि स्वितरुचिशुतुण्डीर्विषयम् परिष्कुर्वाणासौ परिहसित नीलोत्पलरुचिः स्तनाभ्यामानं मे काङ्क्षिततरु दृसामयि सा सुकृतफलपाण्डिच्य गरिमा कृपाधारा द्रोणी कृपणधिषणानाम् प्रणमाता विहन्ती सन्तापं निगममुकुटोत्थं सकलिका परा काञ्चीलीला परिचयवती पर्वतसुता गिरां नीरीदेवी गिरिशपरतन्त्रा विजयते कविपस्त्रीकन्दस्कृतपरिपाटिहिमगिरे विधात्री विश्वेषां विषमसरवीरध्वजपटी सखीकम्पानद्याः पदहसितपाठोच युगले पुराणे पायान् पुरमधनसाम्राज्य पदवी पतविवाच्पुरमधन साम्ब्राच्य पतविवाच्य। दरित्राण दरधलिततापिंच सुशुमाँ। स्नाना क्रान्ता तरुणहरिणान्काङ्कितकचाः हरादीनाविबुधमुकुटीचम्बितपदा ना कदा कम्पातीरे कदय विहरमो गिरिसुते वरीवर्तुं स्थेमा त्वयि मम गिरां देवी मनसो वरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचतु प्रज्ञाजननि जडिमानपरजनि सरीसत्तुस्थैर्यं जननि मयि कामाक्षि करुणा क्षणाते कामाक्षि कामाक्षि भ्रमरसुषमासि क्षण कुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदा नरीनर्तुस्त्वैरं वचनलहरी निर्जरपुरी सरिद्वीची नीचीकरणपटुरास्य मम सदा कृष्णार्पण